अथ श्रीमाहेश्वरतन्त्रे अष्टाविंशं पटलम् पार्वत्युवाच पुनर्ब्रूहि महादेव यथा स्याद् भजनोदयः कम्बा गुरुमुपासीत कथं ज्ञानोदयो भवेत् शिव उवाच साधु पृष्टं त्वया भद्रे प्रवक्ष्यामि यथा तथं गोपनीयं प्रयत्नेन दर्शयेन्नैव कस्यचित् मायाग्रस्तमिदं विश्वं नाना दुःखभयातुरं अनित्य भवसंताप परितप्त समन्ततः कालदण्डभुजङ्गेन ग्रस्तमानमहर्निशं दृष्ट्वा विरक्तः सततं स्वात्मनः शिवहेतवे सद्गुरोः शरणं यायात् शुद्धभावेन भामिनी गुरवो बहवः सन्ति दीपवच्च गृहे गृहे दुर्लभा गुरवो देवी सूर्यवत् सर्वदीपकाः गुरवो बहवः सन्ति शिष्यवित्तापहारकाः विरला गुरवो देवि शिष्यहृत्तापहारकाः शुद्धान्वयः शुद्धचेताः शुद्धवेषः शुभाकृतिः शुभवादी शुभाचारः शुद्धभावः शुचिः स्वयं वेदशास्त्रार्थतत्त्वज्ञो लोकसङ्गविवर्जितः अलोलुपः सुशीलश्च दयादाक्षिण्यसंयुतः त्यागी विरागी गुणवान् गुणज्ञः शिष्यवत्सलः येन केनापि सन्तुष्टः शरण्यः क्रोधवर्जितः स्वसिद्धान्तार्थतत्त्वज्ञो मितवाक् लोकबल्लभः पवित्रः संशयच्छेत्ता कृष्णप्रेमपरिप्लुतः एवंविधं गुरुं ज्ञात्वा कृपापीयूषवर्षिणम् फलपुष्पादिहस्तश्च गच्छेद् अभिमुखं गुरोः गुरोर्मन्दिरमासाद्य नत्वा तद्देहलीं प्रिये आज्ञया सद्गुरोर्देवि दक्षपादपुरःसरम् प्रविश्य तद्गृहं साक्षात् दण्डवत् प्रणमेच्च तम् भोनाथ करुणासिन्धो संसारार्णवतारक भ्रान्तं संसारगहने नानातापसमाकुले अत्यन्तदीनहृदयं सर्वसाधनवर्जितम् अज्ञानपङ्कनिर्मग्नम् मामुद्धर दयानिधे अहं त्वां शरणं प्राप्तः शरण्यस्त्वं दयानिधि अविलम्बेन संसारविच्छेदं कुरु मे प्रभो एवं सम्प्रार्थितः सोऽथ गुरुनाथः कृपानिधि पूर्वं परीक्षितं विप्रं वर्षेणैकेन सुन्दरी वर्षाभ्यां क्षत्रियं देवि वैश्यं संवत्सरैस्त्रिभिः चतुर्भिर्वत्सरैः शूद्रं बोधयेद्विरहातुरम् यदि चेद्वासना जीवस्तदा बोध्यश्च सर्वथा स्वाप्निकश्चेत्तदा त्याज्यः अधिकारविपर्ययात् परीक्षालक्षणैर्देवि पुरा प्रोक्ता मया नघे अपरीक्षितजीवाय वितरेदि यदि बोधनम् न गुरुं तं विजानीयात् वासनापि न सा भवेत् शिष्येभ्यो धनमादाय सुखी स्याम् इति यस्य धीः न गुरुं तं विजानीयात् केवलं धूर्त एव सः
धनाहारार्जने युक्ता दाम्भिका वेषधारिणः भ्रामयन्ति जनान् सर्वान् ज्ञानिवत् प्रियदर्शनाः शिष्येणापि गुरुर्देवि परीक्ष्यः सर्वथैव हि यद्यज्ञानवशात् शिष्यो गुरुं लक्षणवर्जितं जानीयात् तत्क्षणं त्यक्त्वा गुरुमन्यं समाश्रयेत् गन्धलुब्धो यथा भृङ्गः पुष्पात् पुष्पान्तरं व्रजेत् ज्ञानलुब्धस्तथा शिष्यो गुरोर्गुर्वन्तरं व्रजेत् त्यजेन्मित्रममर्मज्ञं नारीं चोऽव्यभिचारिणीम् अहन्तादुष्टसम्बन्धं ज्ञानहीनं गुरुं त्यजेत् न दत्सु पञ्चवाद्येषु ब्राह्मणेषु पठत्सु च गायन्तीषु तथा स्त्रीषु शिष्यं सम्बोधयेद्गुरुः आदौ शिष्यस्य देहं तु शोधयेन्निपुणो गुरुः असंस्कृतशरीरस्तु न योग्यः स्यात् कथञ्चन कृतस्नानं समाहूय मुखाग्रे स्थापयेच्च तं शुभासनश्वेतवस्त्रवसानं मलवर्जितम् बोधयेत्तद्हृदाम्भोजे प्रदीपकलिकाकृतिः आत्मचैतन्यमीशानि तच्च स्वात्मनि योजयेत् ततोऽस्य पदयुगले भुवनानि चतुर्दश लिङ्गदेशस्य भूतानि चिन्तयेत् परमेश्वरी अवशिष्टानि तत्त्वानि चिन्तयेद्हृदयाम्बुजे कण्ठदेशे नादबिन्दुगुणांश्च परिचिन्तयेत् ब्रह्मरन्ध्रे परं ब्रह्म पुरुषं प्रकृतीश्वरम् एवं सञ्चिन्त्य देवेशि जुहुयात्तान्यनुक्रमात् जुहुयाल्लिङ्गदेशस्य भुवनानि चतुर्दश लिङ्गदेशस्थभूतानि हृदि तत्त्वेषु होमयेत् हृदयस्थानि तत्त्वानि बिन्दुनादे च ह्यर्पयेत् ब्रह्मरन्ध्रे चिते देवि परब्रह्मणि निष्कले नादबिन्दुगुणान् हुत्वा प्रपञ्चविलयं स्मरेत् निष्प्रपञ्चं तदा शिष्यं बोधयेत् परमेश्वरी न वर्णेषु तदा कश्चित् ब्राह्मणक्षत्रियादिषु न देवोऽसि न गन्धर्वो नासुरः पन्नगोऽपि वा न त्वं देहो न त्वद्देहो नेन्द्रियाणि तथा मनः न च प्राणो न बुद्धिस्त्वं नाहङ्कारो भवान्मतः क्षरः सर्वप्रपञ्चोय मक्षरे प्रतिबिम्बितः अक्षरस्य दिदृक्षाभूद् ब्रह्मलीलावलोकने तत्प्रियाया भवत्कामोऽक्षरलीलानिरीक्षणे तत इच्छा समुद्भूता ब्रह्मण्यज्ञानमसृजत् मोहाण्डं प्रविशन् साक्षी ददर्श स्वप्नगं जगत् तत्र वृन्दावने रासलीलायां रमिता प्रिया अन्तर्हिते प्रिये कृष्णे दुःखाद्दुःखतरं गता कालमायान्धकारोऽस्मिन् भ्रान्तासि बहुधा मुधा श्रीकृष्णस्य प्रिया चासि पूर्णस्य परमात्मनः उद्बुद्ध्य स्वप्नतश्चित्ते प्रियाभावं निजं श्रय तिरोभूय च शनकैर्मायादेहमनीप्सितं क्षरं चैवाक्षरं हित्वा स्वपतिं पुनरेष्यसि ब्रह्मानन्दरसज्ञानां ब्रह्मज्ञानवतां सतां
पद्धतिं ब्रह्मसृष्टीनां वक्ष्यामि शृणुसुन्दरी। गोत्रमुक्तं चिदानन्दं ब्रह्मानन्दो हि सद्गुरुः शिखाज्ञानमयो प्रोक्ता सूत्रमक्षररूपकम्। किशोरी परमेष्टा च सेवनं पौरुषोत्तमं पातिव्रत्यमनन्यत्वं साधनं समुदाहितम्। बृन्दावनं नित्यमुक्तं विलाससुखसंज्ञकं जाप्यं च युगलं नाम तारतम्यो मनुः स्मृतः। ब्रह्मविद्या परा देवी देवो ब्रह्मसनातनं शाला गोलोक इत्युक्तो द्वारमूर्ध्वमुदाहितम्। स्वसंवेदः समादिष्टः फलं नित्यविहारकं दिव्यब्रह्मपुरं धाम परात्परमुदाहितम्। सद्गुरोश्चरणं क्षेत्रं सर्वशुद्धिकरं परं यमुनासंज्ञकं तीर्थं मननं प्रेमलक्षणम्। श्रीमद्भागवतं प्रोक्तं श्रवणं सारमद्भुतं ऋषिः प्रोक्तो महाविष्णुर्ज्ञानं जाग्रत्स्वरूपकम्। आनन्दाख्यं कुलं प्राप्तं नित्ये धाम्नि प्रकीर्तितं सम्प्रदायश्चिदानन्दो निजानन्दैः प्रकाशितः। एवं पद्धतिराख्याता पुरुषोत्तमसंज्ञिका वर्तितव्यं ततो भद्रे साधनैरात्मलब्धये। प्रबोध्यैवं गुरुस्तस्मिन् चैतन्यं परमेश्वरी दिव्यदृष्ट्यावलोकेन स्थापयेत् पुनरेव तत्। ब्रह्मरन्ध्रपथा तस्मिन् चावतीर्णम् इति स्मरन् कण्ठदेशे नादबिन्दु स्थापयेच्च ततः परम्। तत्त्वानि हृदयाम्भोजे लिङ्गे भूतानि पञ्च च ततः पादप्रदेशे तु स्थापयेद्भुवनाबलिम्। एवं विराजं संस्कृत्य ततो मन्त्रं समादिशेत् मन्त्रोपदेशतः पूर्वं गुरुं सम्पूजयेत् प्रिये। सर्वस्वदक्षिणां दत्त्वा कृतकृत्यो भवेद्धि सः तदर्धं वा तदर्धं वा तदर्धार्धमथापि वा सन्तोषयेद्गुरुं भक्त्या धनधान्याम्बरादिभिः अन्येभ्योऽपि यथाशक्ति भूषावस्त्रादिकं ददेत्। साष्टाङ्गं च ततो देवि दण्डवत्पतितो भुवि प्रणमेद्गुरुमात्मीयं गुरुरुत्थापयेच्च तम्। उपवेश्य पुनः पार्श्वे लीलाभेदान् समादिशेत् लीलाभेदा गुरुमुखाद् बोद्धव्या एव सुन्दरी। ततो रहोरहश्चैव संस्थितो भावयेच्च तान् प्रियाभावो यदा बुद्धेः कृतकृत्यो भवेत्तदा। इति ते विहितं देवि गोप्याद् गोप्यतरं च यत् समासेन महादेवि भूयः किं श्रोतुमिच्छसि। इति श्रीनारदपञ्चरात्रे श्रीमाहेश्वरतन्त्रे शिवपार्वतीसंवादे अष्टाविंशतितमं पटलम्।